जोशीजी महोदयाः, रूसदेशतः समागताः महोदयाः, अन्ये च सर्वे अस्माकं प्रियबान्धवाः, शोधकर्तारश्च। अद्य पुराणविषयम् अधिकृत्य किमपि विचारयितुं वयं सर्वे अत्र समुपस्थिताः स्मः। तद्विषये प्रथमं तावत् पद्यत्रयेन भवतामपि स्वागतं, विषयस्यापि स्वागतम्। अमल पुराण कथा रस लोलुप सभ्य सनातन ते नमनम्, कलिमल पंक विनिर्गत पंकज कोश मधुव्रत ते नमनम्, हरिपद पद्म पराग विभूषित भालतल प्रिय ते नमनम्, सरस समाज गति प्रभवेदिति चिंतन पंडित ते नमनम्, सरस समाज गति प्रभवेदिति चिंतन पंडित ते नमनम्। वयं सर्वे यदा यदा पुराणस्य चर्चां कुर्मः, अष्टादश पुराणानां चर्चां कुर्मः, उपपुराणानामपि वैदिक साहित्यस्यापि, परन्तु वस्तुतः पुराणे एतल्लिखितमस्ति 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 इति तु अस्ति एव, नास्ति तत्र चिन्ता। चिन्ता अस्ति यत् किं पुराणे जल्लिखितमस्ति तस्य अधिग्रहणं कथं स्यात् जनानां कृते। यतो हि समयानुकूलं लोकानां भाव परिवर्तनं जायते, परन्तु पुराणानां ये लेखकाः आसन्, अस्माकं बाबा व्यास महोदयाः, तेषां लेखनी तादृशी विशुद्धा परिमार्जिता सिद्धा आसीत् यत् तेन तदा जल्लिखितं तत् इदानीमपि समाजे तथैव दृश्यते यथा तस्मिन् काले आसीत्। महाभारतस्य एकं पद्यमस्ति, तत् श्रुत्वा इदानीमपि सर्वे वक्ष्यन्ति यत् किमेतत् तदापि आसीत्। तत्र लिखति व्यास महोदयः, गजो गजो भगदत्तस्य प्रेक्ष्यमानो मुहुर्मुहुः न शृणोति वचस्तस्य निर्धनस्य बधूरिव। पश्यन्तु न उपमालङ्कारस्य प्रयोगः, कि निर्धनस्य बधूरिव या दशा इदानीं दृश्यते सा दशा तदानीमपि आसीत् किम्? यदि आसीत् तर्हि समाजे को भेदः? वयं सर्वे मानवानाम् उच्चावच गतिर्भवति, लम्बायमानः, लघु, स्थूलः, दुर्लभ इत्यादि, परन्तु भावानां या स्थितिः वर्तते तत्र परिवर्तनं नास्ति। अतः व्यास महोदयेन श्रीमद्भागवते लिखितं, निगमकल्पतरोर्गलितं फलम् सुखमुखादमृतद्रव संयुतं पिबत भागवतं रसमालयं मुहुरहो रसिकाः भुवि भावुकाः। अर्थात पुराणस्य श्रोतारः द्वयः एव, रसिकाः भवन्तु भावुकाः भवन्तु वा। यदि न रसिकाः न भावुकाः तर्हि पुराणस्य श्रोतृत्वम् अपि नार्हन्ति वक्तृत्वस्य चर्चैव का। रसिकाः कदा भवन्ति जनाः? यदा ज्ञानिनो भविष्यन्ति।
जतो हि रस परिज्ञानम अतएव स्मरण तो भक्ति हरिना उत्तमासीत साहित्य संगीत कला विहीन साक्षात पशु पुच्छ विषाणहीन अस्य तात्पर्यम एतत् नासीत् जद रघुवंशं न ज्ञातं तर्हि पशुत्वं दत्तम् साहित्य शब्दस्य अर्थः वर्तते यत् जनानां मानसिकं यत् साहित्यं साहित्यं किं सहयोगस्य भावः तो यदा परस्पर मानसिक सहयोगस्य भावनायाः अभिज्ञानं न स्यात् तदा पर्यन्तं साहित्यं नास्ति यदा साहित्यं नास्ति तदा किमपि नास्ति तर्हि भागवत श्रोतारः रसिकाः भवन्तु भावुकाः वा भवन्तु तेन किं स्यात् तेन पौराणिक लाभः स्यात् पौराणिकानां या कथा इदानीं श्रूयते इदानीं कथालपन मात्रेण इदानीं वयं यत् पुराणस्य अध्ययनं मया कृतं भवतु नाम पुराणेषु कमपि पुराणं पठन्तु नाम नास्ति तत्र चिन्ता नास्ति तत्र व्यक्तिवादः कमपि पठन्तु सर्वत्र एक एव तत्त्वमस्ति जब वसुधैव कुटुम्बकम असमेषां विश्वस्य कल्याणं स्यात् पश्यन्तु न तत्र यदि तदीय ज्ञानस्य चर्चा क्रियते पुराणगत तो एकस्य पुराणस्य अध्ययनं कुर्वन्तु नाम अष्टादश पुराणानां ज्ञानं भविष्यति यतो हि ज्ञाने पार्थक्यं नास्ति ज्ञानं तदेव सेब का फल गिरा जमीन पर तो कोई उस महोदय से पहले सेब ऊपर चला जाता था ऐसी बात नहीं थी सेब पहले भी गिरता था इदानीं अपि पतति परंतु तत्र जेन सूक्ष्म धिया अध्ययनं कृतं स विद्वान् तथैव तस्मिन् पुराणे या कथा वर्णितास्ति तत्र सारं किमस्ति तद्धेयम् जतो हि पुराणे भागवते उक्तं ब्रूहि सूत कथा सारम् न तु कथां ब्रूहि सूत कथा सारम् वयं केवलं कथां शृणुमः न तु सारम् यदि सारं शृणुमः तर्हि कामक विमानस्य चर्चा वर्तते श्रीमद्भागवते कामक विमान कामेन गच्छति कामं किं नाम स्वकीय इच्छया मैंने मनसा कंट्रोल पायलट कहेगा उड़ जा तो उड़ गया पायलट कहता है नीचे आ जा और कमाल की बात है कर्दम ऋषि के कामक विमान में 6 डिपार्टमेंट थे अच्छा डिपार्टमेंट में 6 ऋषियां निवास करती थी एक कंपार्टमेंट में जाइए बसंत मिलेगा दूसरे में ग्रीष्म मिलेगा दूसरे में वर्षा मिलेगा तो फिर ऋषि मिलेगा एतादृशा वैद्यादिशी वैज्ञानिकी संपत्ति अस्माकं पुरतः आसीत् परंतु न जाने कुत इयं भ्रान्तिः प्रचलिता यत् संस्कृते यत् लिखितमस्ति तत्सर्वम् एवमेव वर्तते परंतु अहं पृच्छामि यदि एवमेव लिखितमस्ति यदि ज्ञानस्य चर्चा नास्ति तत्र या कथा वर्तते कथायामपि क्वचित् अंतरिक्ष विज्ञानस्य क्वचित् आध्यात्मिक विज्ञानस्य क्वचित् भौतिक विज्ञानस्य चर्चा वर्तते कथा शृण्वन्तु नाम कथा श्रावयन्ति वाचकाः मृषाधर्मस्य भार्यासीत् मृषाधर्मस्य भार्यासीत् दम्भं मायां च शत्रुहन् असूत मिथुनं तत्त निर्तिर्जगृहे व्रजः मृषा माने झूठ ये अधर्म की पत्नी थी अधर्म उसका वर्णन है अब यह स्पष्ट प्रमाण है कि अधर्म जो प्रचारित होता है उसका सहयोगी सर्वप्रथम है झूठ और उसका बेटा कौन होगा तो दंभ अहंकार यह होगा ध्रुववंश वर्णन कर लीजिए हम कहानी सुनते हैं कि ध्रुव ऐसे हुए
उनको ये हुआ, उनको ये हुआ। परंतु पश्यतुनां तत्र वंशवर्णनं व्यासमुखात् प्रजापतेर्दुहितरं सुषमाणस्य वै ध्रुवः उपये मे भ्रमिं नाम तत्सुतौ कल्पवत्सरो। ध्रुवस्य पत्नी अभवत् भ्रमी, एतन्नाम समाजेन भवति। भ्रमी अर्थात् किं? भ्रमण क्रिया। भ्रमण क्रिया बलादेव इदानीं संवत्सरः प्रचलति। भ्रमण होता है धरती का, उसी के कारण नक्षत्र ग्रह जो है अपना राशि में संक्रमण कर रहे हैं, हमारा वत्सर चल रहा है, कल्प चल रहा है। ये सारे केवल कथनीय कहानी नहीं है बच्चे की, बल्कि ये कहानी के ब्याज से हमें तत्त विज्ञान का अध्ययन कराते हैं। अस्माकं दायित्वमस्ति तत्त कथातः सार रूपेण जद विज्ञानम तद विज्ञानस्याध्ययनं कर्तव्यम्। यदि साहित्यिक विषय से चर्चा क्रियते तर्हि भागवते श्रीमता व्यासेन तादृशस्य अलङ्कारस्य प्रयोगो विहितो वर्तते यत् काव्यादपि उच्चैः प्रतीयते। तत्र प्रयोगं पश्यन्तु नाम प्रकृतिवर्णनमस्ति, वर्षाशरदवर्णनं, तत्र आध्यात्मिक ज्ञानं कीदृशमस्ति। अलङ्कारः करोति किं? प्रत्यक्षं यदस्ति तत् प्रदर्शनेन आध्यात्मिकं यदस्ति तस्य बोधं कारयति। निशा मुखेषु खद्योता तमसा भान्ति न ग्रहाः जथा पापेन पाखंडाः नहि वेदाः कलौ युगे। स्पष्टम् उपमालङ्कार से प्रयोगो वर्तते। जथा निशा मुखेषु खद्योताः तमसा एव भान्ति तथैव पाखंडाः पापे नैव भान्ति न वेदाः। इत्यपि लिखितं कदा? कलौ युगे। अर्थात कलौ एतत् सर्वं भविष्यति। श्रुत्वा परजन्य निनदं मंडूकाः व्यसृजन् गिरः। जब मेघ की आवाज आती है तो मेढक चरचराने लगते हैं। अतुष्णीम शयानाः प्राग जदवत् ब्राह्मणा नियमात्य। बाकी सारे वैसे ही चुप हो जाते हैं जैसे ब्राह्मण अगर अपना कर्म करना छोड़ दे, आत्मविश्वास से विलग हो जाए तो फिर उसकी जीवा बंद हो जाती है। एतादृशं तत्व ज्ञानम पदे पदे वर्तते। मया तु क्वचित् क्वचित् एका पंक्ति उद्धृता वर्तते, परंतु एकस्मिन् पुराणे यदा एकस्यां पंक्तौ एतादृशं ज्ञानं सन्निहितम् अस्ति तर्हि अस्माकं पार्श्वे तु अष्टादश पुराणानि सन्ति, चतुर्वेदाः सन्ति, उपनिषदाः सन्ति। तर्हि एतेषाम् अध्ययनं यदि वयं कुर्मः, परन्तु अध्ययनं कुर्मः रसिकाः भूत्वा वा भावुकाः भूत्वा, यावत् पर्यन्तं रसिकत्वं भावकत्वं न याति तावत् पर्यन्तं सारज्ञानं न भवति। यावत् पर्यन्तं सारज्ञानं न भवति तावत् पर्यन्तं पुराणस्य या मर्यादा यत् सूत्रं तस्य ग्रहणं न भवति। अतः भवन्तः सर्वे यदा कदा यस्य ज्ञानस्य चर्चा यदि क्रियेत पुराणेऽपि तदेव अस्ति यद् वेदे सूत्ररूपेण प्रतिपादितमस्ति, तस्यैव व्याख्या क्रमशः आयाता। पुराणमपि तथैव ध्येयं, नास्ति तत्र कश्चित् दोषः। तत्र सारतत्त्वं गृहीतव्यं भवद्भिः। एतावत्कालपर्यन्तं श्रुतं माम्, अतः भवन्तः अपि धन्यवादाः, संयोजकोऽपि धन्यवादाः।